ప్రీతికరమైనటువంటి కార్తీక మాసంలో హరిహరుడు సుతుడు అయ్యప్ప స్వామికి భజన చేసుకుంటున్నాం. మీ చౌకీల మీద చిత్రపటాన్ని ఏర్పాటు చేశాం. అర్చక స్వాములు ఆదేశించిన తర్వాత చక్కగా మీరు మీ స్వహస్తాలతో పూజ చేయొచ్చు. దయించి అందరూ కూర్చోవలసిందిగా కోరుతున్నాం. కూర్చొని పూజ చేసుకుందాం. ప్రారంభించవలసిందిగా కోరుతున్నాం. प्रणोदेवी सरस्वती वाजेभिर्वाजिनीवती धीनामभिक्रियवतो गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। उद्दीप्यस्वजातवेदो भग्नन्निरृतिं मम पशोगुश्च मह्यमावह जीवनं च दिशो दिशा। ॐ देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रे जमोर्जन्दुहानाधेनुर्वागस्मानुपसुष्टुतैतो अयं मुहूर्तः सुमुहूर्तो अस्तु सर्वं शुभमस्तु। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतेतीन्द्रयुगं स्मरामि। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिर्ध्रुवानीतिर्मतिर्मम स्मृतेर्भूतिर्ध्रुवानीतिर्मतिर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमयं नित्यं व्रजामि शरणं हरिम् सर्वदा सर्वकार्येषु नास्ते मङ्गलम् शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शचीपुरन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्रीसीतारामाभ्यां नमः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। नेत्राजम्य केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः विशेषाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः धोक्षयाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्ण नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः। उत्तिष्ठन्तु बोधविशाचाः एते भूमिभारकाः येषां विरोधेन ब्रह्मकर्म समारभे। ॐ भूः ॐ भुवः ॐ भुवः ॐ महः ॐ जनः ॐ तवः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्सुवरो लोककल्याणार्थं यजमानस्य पात्रदक्षं ब्रह्मभूर्भुवस्सुवरो लोककल्याणार्थं यजमानस्य पात्रदक्षे द्वारा श्रीपरमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं शुभाभ्युदयार्थं च शुभे शोभने मङ्गले मुहूर्ते अत्र पृथिव्यायां जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णा गोदावर्योर्मध्यदेशे
श्री पूर्ण पुष्करांबा समेत हरिहरपुत्र श्री धर्मशास्त्र अय्यप्प स्वामी दिव्य सन्निधो कोटि दीपोत्सव समये कोटि दीपोत्सव समये समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधो अस्मिन् श्रीवर्तमान विहारक चांद्रमानेन प्रभवाय संवत्सराणां मध्ये स्वस्ति श्रीमन्मथनाम संवत्सरे दक्षिणायने शरदृतो कार्तीक मासे शुक्लपक्षे सप्तम्यां पत्रे दक्षिणायने शरदृतो कार्तीक मासे शुक्लपक्षे सप्तम्यां सौम्यवासरे शुभवासरे शुभ नक्षत्रे शुभयोगे शुभ नक्षत्रे देशे अस्मिन् राष्ट्रे अस्मिन् ग्रामे अस्मिन् पट्टने समस्त भक्तेनानां क्षेमस्थैर्य धैर्य वीर्य विजयाभयायुरारोग्यैश्वर्याभिवृद्ध्यर्थं लोक कल्याणार्थं पूर्ण पुष्कलांबा समेत हरिहर पुत्र श्री धर्मशास्त्र अय्यप्प स्वामी महापड़ी पूजा महोत्सवाक्ये कर्मणि निर्विघ्नेन परिसमाप्त्यर्थं लक्ष्मी गणपति आवाहनार्चनोपचार षोडशोपचार पूजां करिष्ये तरंग कलशाराधनं करिष्ये कलशे शुदावति पवित्रे परिषिच्यते करिष्ये कलशे शुदावति पवित्रे परिषिच्यते यज्ञेश्वरधरे वायुरकं सर्वं विश्वभूतान्यापप्राणावापपशभापो नमापो सम्राडपो विराडापस्त्राडापश्चन्दाकस्यापो ज्योतिषस्यापो योगस्यापो सत्यमापस्सर्वा देवता भो भोद्भवस्तु वराभो नर्मदे सिन्धु कावेरी यमुनेऽस्मिन् सन्निधिं कुरु तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी विख्याता पञ्चगङ्गा प्रकीर्तिता पूजा द्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य देवीं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य देवं सम्प्रोक्ष्य देवीं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य प्रार्थनं च करिष्ये पुष्पाक्षरां गृहीत्वा ध्यानम् ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्सेदसादनम् ॐ निधीनां त्वा निधिपतिं हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्सेदसादनम् निधीनां त्वा कविपतिं हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्सेदसादनम् गणपतये नमः प्रार्थनापूर्वक नमस्कारां समर्पयामि ओम असनेते पुनरस्मासु चक्षप्रणप्राणमिहनो देहि भोगं योगस्येम सूर्यमुच्चरन् नमते मृळयानस्वस्ति अमृतं वै प्राणानेव यथा स्थानमुपक्वयते स्वामिन् सर्वजगन्नाथाय यावत्पूजावसानकम् तावत्त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु स्थापितो भव स्थापितो भव सन्निरुद्धो भव अवकुण्ठितो भव प्रसीद स्थापितो भव सन्निरुद्धो भव अवकुण्ठितो भव प्रसीद प्रसीद ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि लक्ष्मी गणपतये नमः नवरत्नखचितहेम सिंहासनं समर्पयामि लक्ष्मी गणपतये नमः पादयोः पाद्यं समर्पयामि गणपतये नमः हस्तयोः अर्घ्यं समर्पयामि लक्ष्मी गणपतये नमः मुखे आचमनीयं समर्पयामि स्नानम् आपोजिष्ठामयो भवस्तान ऊर्जे दधातना यजक्षसे योगश्यवतमोरसस्तस्य भाजयते हनः मातरः मारङ्गमामवो यस्य क्षया यजिन्वधा मातरः मारङ्गमामवो यस्य क्षया यजिन्वधा जनयथा जनः ॐ लं नमस्ते गणपतये प्रत्यक्षं दत्त्वमसि त्वमेव केवलं कर्तासि केवलं दत्तासि त्वमेव केवलं हर्तासि एव सर्वं खल्विदं ब्रह्मासि साक्षादात्मासि नित्यं वच्मि सत्यं वच्मि ब्रह्म अवक्तारम् श्रोतारम् अवधातारम् अवधातारम् अवारोचानववदिष्यम् अवपुरस्तादो उत्तरात्तादो अवदक्षिणात्तादो उत्तरात्तादो अवधरात्तादो उत्तरात्तादो अवधरात्तादो मां पाहि पाहि समन्ता वाङ्मयस्तं चिन्ह
जगन्मयः आनन्दमयस्त्वं ब्रह्ममयः सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्त्वत्तो जायते सर्वं जगदन्तस्तिष्ठति सर्वं जगदन्त्वैलयमेस्यते सर्वं जगदन्तय प्रत्येते भूमिरापो नलो निलो नभः परिमितापदानि गुणत्रयातीतः देहत्रयातीतः देहत्रयातीतः कालत्रयातीतः मूलाधारे स्थितोऽसि नित्यं गीतः कालत्रयातीतः मूलाधारे स्थितोऽसि नित्यं शक्तित्रयात्मकः योगिनो ध्यायन्ति नित्यं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सवरो नारीन् पूर्वमुच्चार्य वर्णारीन् स्तदनन्तरम् अनुस्वारः परतरः हेन्दुलसितम् नारीरुद्धम् हीनत्तव मनस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगंहिता सन्धिः वैशाखमेषे विद्या ऋषिः गायत्री हिरा सन्धिः वैशाखमेषे विद्या ऋषिः गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अपरिञ्चवृतं हस्ते बिभ्राणं मोषकद्वयम् रक्तं लम्बोदरं शोर्पकर्णकं रक्तवाससं रक्तगन्धानुरक्ताङ्गं रक्तपुष्पे स्तभोजितम् भक्तानकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं चतुश्चारो प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने च मधुराय वरदमूर्तये नमो नमः भद्रन्दराजो स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रम् अभिवस्ता सुवसरान्यविषभेदेन स्वर्गा पूयमानः अभियन्द्रा भर्तवेन हिरण्याभ्यश्वान् रतिना देवसोम गणपतये नमः वस्त्रार्धे अक्षतां समर्पयामि पवित्रं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयस्यमग्रयं प्रपञ्चशुभ्रं यज्ञापवेतं बलवस्त्वतेजः गणपतये नमः उपवेदात् प्रपञ्चशुभ्रं यज्ञापवेतं बलवस्त्वतेजः गणपतये नमः उपवेदार्थं अक्षतां समर्पयामि गन्धद्वारान्दुराधर्षां नित्यपुष्टाङ्करेशने ईश्वरेकं सर्वभूतानां तामिहोपक्वये श्रियम् गणपतये नमः दिव्यस्त्रे चन्दनं समर्पयामि आयने ते परायणे दोर्वारोहन्तु पुष्पिनी भगास्तमुण्डले कानि समुद्रस्य गृहाणि अलङ्करणार्थं इमे अक्षतां समर्पयामि पूजयामि पुष्पैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णिकाय नमः ॐ लम्बोदराय कपिलाय नमः ॐ गजकर्णिकाय नमः ॐ लम्बोदराय नमः विकटाय नमः ॐ विघ्नराजाय नमः ॐ गणाध्यक्षाय नमः ॐ बालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः कालोचितपरिमलपत्रपुष्पाणीं समर्पयामि धूपम् ॐ धोरसिधोर्वधोर्वन्तं धोर्वयं धोर्वन्तं गणपतये नमः धूपमाघ्रापयामि त्रिवर्तसंयुक्तं वह्निना योजितं प्रियम् मङ्गलं दीपं त्रैलोक्यनिविरामः भक्त्यादेव प्रयच्छामि देवाय परमात्मने ज्योतिर्नमोऽस्तुते गणपतये नमः द्वारिपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यम् गायत्र्याभिमन्त्र्या
प्रोक्ष्य परिशिच्य अर्धन्त्वा सत्येन परिशिञ्चामि सायं परिशिञ्चते लक्ष्मी गणपते नमः सत्यस्काल नारिकेल कदली फलकाश्मेन कमल सायं परिशिञ्चते लक्ष्मी गणपते नमः सत्यस्काल नारिकेल कदली फलकाश्मेन कमलप्रदानमे फल सुस्वाद फलजं वीरफल अमृतपरामृतरसनैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ प्राणाय स्वाहा ॐ ध्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा पानीं समर्पयामि पूर्वाभिधानवश पूर्वापोषणं समर्पयामि तरापोषणं समर्पयामि पादोक्षालयामि पादोक्षालयामि आचमनीयं समर्पयामि ताम्बूलं भोगे बलेश्च कर्पूरेन्नागवल्लीदलैर्युधम् चोदसमायुक्तं ताम्बूलं प्रतिगृह्यता गणपतये नमः ताम्बूलं समर्पयामि चोदसमायुक्तं ताम्बूलं प्रतिगृह्यता गणपतये नमः ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि मङ्गलनीराजनदीपम् अघोरेभ्यो रघोरेभ्यो घोरघोरतरेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तरुद्ररूपेभ्यः गणनाथाय मङ्गलं गुणसिन्धवे मङ्गलानां निवासाय कैलासवासाय मङ्गलम् दीपं दर्शयामि विराजनान्ते शुद्धाचमनीयं समर्पयामि धारयामि जय बोलो गजानन महाराज की जय हर नमः पार्वतीपदये हर हर महादेव हर पार्वतीपदये हर हर महादेव हर ఒక పక్క ప్రదోషకాల పూజ జరుగుతున్నాయి, మరో పక్క హరిహరసుతునికి అయ్యప్ప పడి పూజ కొనసాగుతోంది. ఇక మన రోజువారీ కార్యక్రమంలో భాగంగా ప్రవచనామృతాన్ని అందించడానికి ఆధ్యాత్మికవేత్త వేదిక మీద చేస్తున్నారు. తెలుగులోనే కాదు